ं श्रीं ह्रीं क्रीं ग्लौं गं गणपतये नमः सर्वजनं मे वशमानय स्वाहा ॐ ह्रीं श्रीं श्रीमात्रे नमः शिवशक्त्यैकरूपिण्यैर्मों नमः शिवाय ॐ श्रीगुरुभ्यो नमः मुगिलचल्लवेणुगोपालदत्तात्रेय नमः ॐ श्रीनटराजस्वामिने नमः भावना श्रीनटराजहृदयभावनासप्तकम् कामशासनमाश्रितातिनिवारणैकदुरन्धरं पाकशासनपूर्वलेखगणैः समर्पितपादुकं व्याघ्रपादपणि शरादिमुनि च सङ्गनि इत्सभेशमहर्निशं हृदि भावयामि कृपाकरं यक्षराक्षसदा नवोरग किराधिभिरन्वहं भक्तिपूर्वकमत्युदार सुग्रीषुगीत वैभवशालिनं सभेश महर्ज हृदय भावया कृपाक कालपाश निपीडित मुनि बालक स्वदाचक अग्रगण्यम शेष भक्तजन उघक सदी सदीडित रक्षि सकसावती जघान यम चित्सभेशमघन्निशं हृदि भावयामि कृपाकरं धीकरोदकपूरकैर्भुव अन्नवीकरणो जतां तद्दुनीमभिमानिनीमति दुश्चरेण समाधिनां तोषितस्तु भगीरदेन दधारयोशिरसा सभेशमहन्निसंहृदि भावयामि कृपाकरं योगिनः सनकर्दयो मुनिपुङ्गवामि मलाशया दक्षिणाभिमुखं गुरोसमुपास्य शिवमादर सिद्धिमापुरनूपमां तमनन्यभावयुतस्त्वहम् जित्भे बगन्नीशं भावया कृपाकर क्षीरसागरमंदनोद्भव कालकूटम निग्रह मनसुरासुर परोजि रक्षति जगत्र निपीयत जित्थे मृदि भावयामि कृपाकरम् सर्वदेव मयम् जमेव भजन्ति वैदिक सत्तम ज्ञान कर्म विबोधक सकलाग मस्तुति पूर्वक आहुरेव यमीश मादर तच्छतम् सकलेश्वरम् इच्छभेश वहर्निशं हृदि भावयामि इत्थवेशमहन्निशं हृदि भावयामि कृपाकरं इत्थवेशमहन्निशं हृदि भावयामि कृपाकरम् इति नटराजहृदयभावनासप्तकम् गोत्रं सम्पूर्णम् ॐ नटराजस्वामिनि स्वामिने नमः श्रीनटराजाष्टकम् ॐ कुञ्जरचर्मकृतं वरमं गुरुहासनमाधवगेयगुडं शङ्करमन्तकमानहरं स्मरदाहवगदाहकलोचन मेणधुरं सञ्जलियोगि पतञ्जलिसन्नुतमिन्दुकलाधरमब्जमुखं मञ्जुलसिञ्जितरञ्जितकुञ्चितकुञ्चित वामपदं भज ञ्जरचर्म कृतंबरमम्बुरुहंसनमधवगेयगुडं शङ्करमन्तकमानहरं स्मरदाहकलोचनमेणध्वरं पञ्जलियोगि पतञ्जलिसन्नुतमिन्दुकलाधरमञ्जमुखम् मञ्जुलसिङ्गितरङ्गितकुङ्कित वामपदं भज नृत्यपतिं पिङ्गळ रिपुभङ्गकरं सुरलोकनतं भृङ्गविनीलगलम् भजमानस पापहरं, मङ्गलदम्पवरङ्गपतिं भव सङ्गहरं धनराजसखम् पाणि पाणिनिसूत्रविनिर्मिति कारणपाणिलशब्दमरुतरवम् माधवनादितमद्दलनिर्गतनादलयोधृतवामपदं सर्वजगत्प्रलयप्रभुवक्ष्निविराजितपाणिमुमालसितं पल्लगभूषणमुन्नत सन्नतमानम शिवं चण्डगुणाङ्गित दण्डधरन्तकदण्डकरं वरदण्डव मण्डित हेमसभम् अण्डकरण्ड जवाहसखं नम पाण्डव मध्यमोदकरं कुण्डलशोभितगण्डतलं मुनिवृन्द सकलाण्डधरं जग्रपदानतमुग्रतरासुरविग्रहमध्यपदाम्बुरोहम्

भूति करम चित भूति धरम गत नीति हरम वर गीति नुतम भक्ति युतोत्तम मुक्ति करम सम शक्ति युतम नाम युतम सामनुतम नम सोम भज नित्य मघाद भवाम बुद्धि तारक శూలధరం భవజాలరం నిటలాగ్నిధరం జటిలం జిరవళం నీలగలోజల మంగళసద్గిరిరాజసు మృదుపానితలం శైలకూలాదిపమౌళి నం చలవహీనము పైమికపాలర కాళ విషాచనంతమిళాను అద్భుత సద్బుతలాశరం గిరిశం चित्तहरतु लनुत्त पतिप्रियवृत्त कृतोत्तम गीतिमिमां प्रातः रुमापति सन्नदिगोयदि गायति बत्त्युतो मनसि सर्वसुखं भवितस्य भवत्य मराधिप दल्लवमत्यदिकं नास्ति पुनर्जनिरेति च धामस श्यामभव इति नटराजाकं सम्पूर्णं लोका सुखिनो भवन्तु लोकासमस्ता सुखिनो भवन्तु लोकासमस्ता सुखिनो भवन्तु ॐ शान्ति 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 स्वस्ति मम सहस्राराणानभट्टान् यलवैन हे मेरुचक्रमा नम श्रीमेरचक्रचक्रिकी अर्चना अभिषेक अर्चना षोड़ोपचार पूजा समर्पय ओम, शांति, शांति, शांति शाति स्वस्ति